मातृभ्यः स्वाहा। ॐ उदिधृत्यै स्वाहा। ॐ उदिपुष्ट्यै स्वाहा। ॐ उदितुष्ट्यै स्वाहा। आत्मनः कुलदेवतायै स्वाहा। ॐ श्रीं श्रियै स्वाहा। ॐ महालक्ष्म्यै स्वाहा। ॐ गं गणपतये स्वाहा। ॐ भगवती गौर्यै स्वाहा। ॐ भगवती पद्मायै स्वाहा। ॐ भगवती सत्यै स्वाहा। ॐ भगवती मेधायै स्वाहा। ॐ भगवती सावित्र्यै स्वाहा। ॐ भगवती विजयायै स्वाहा। ॐ भगवती जयायै स्वाहा। ॐ भगवती देवसेनायै स्वाहा। होम धर्म सांगता संसिद्ध्यर्थं तत्सम्पूर्णफलप्राप्त्यर्थं च अमुद्गोत्रनामधेय आचार्य यथाशक्ति यथाश्रद्धया च भक्तिभावपूर्वकं तद्विष्णं तुभ्यं सम्प्रदेयेन बद्धो बलिराजा दानवेन्द्रो महाबलाते नमभ्यं स्वाहा। ॐ अथैकत्रिंशोऽध्यायः। गोप्य ऊचुः स्वाहा। जयति तेऽधिकं जन्मनाभजः श्रेत इन्दिरा शश्वतत्र हि दैत्यदृश्यतां दिक्षुतावकाश्वैधृतस्व त्वां विचिन्वतीं श्रीराधाकृष्णाभ्यां स्वाहा। शरदुदाशये साधुजा ततस्तरशिरोदरश्रीमसादृशा वृन्दावने हृदयामलगाङ्गसङ्गं राधा मुकुन्दयुगलं तदहं नमामि। राधा मुकुन्दयुगलं शिरसं नमामि। ॐ भूर्भुवः स्वः श्रीराधाकृष्णाभ्यां स्वाहा। ॐ अहमेवासमेवाग्रे नान्यद्यत्सत्सः परं पश्चादहं यदेतच्चैव शिष्यस्य स्वं श्रीराधाकृष्णाभ्यां स्वाहा। प्रदेहं यत् प्रति साक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया या लक्ष्मीर्दिव्य। देखी मोर माई मन में मगन भई। महालक्ष्मी का ध्यान। ॐ या सा परम कानी मंदिर में जलवा देखी माई मन स्वाहा। ॐ एतावानसमहिमातोऽध्यायां सुपूर्वः पादौ सदसा भूतानि त्रिपाद्यामृतं देवी स्वाहा। पिता दुर्गहृदयपुरतः पादौ सेहा भवत्पुनः ततो मुखं मुखामृता सनासमे अभिः ॐ विष्णवे स्वाहा। ततो विराटजालस्य देवताभ्यः स्वाहा। अथ पुरुषसूक्तसोमः। ॐ शान्ता स्वाहा। ॐ पृथिव्यै स्वाहा। ॐ गङ्गानदीभ्यः स्वाहा। ॐ सप्तसागरेभ्यः स्वाहा। ॐ मेरवे स्वाहा। ॐ नन्दीश्वराय स्वाहा। ॐ शूलमहाकालाभ्यः स्वाहा। ॐ दक्षादिसप्तगणेभ्यः स्वाहा। ॐ दुर्गायै स्वाहा। ॐ विष्णुस्थानाय स्वाहा। ॐ इन्द्राय स्वाहा। ॐ अग्नये स्वाहा। ॐ यमाय स्वाहा। ॐ निरृतये स्वाहा। ॐ वरुणाय स्वाहा। इसके पूर्व सर्वतोभद्र मंडल के देवताओं के ओम, इसके बाद करें सर्वतोभद्र के बाद पुरुषोत्त श्री सूक्त। ॐ रुद्राय स्वाहा। ॐ परदेशनो एतिर्संवृत्तिभितः अथो रुद्राय स्वाहा। ॐ रुद्राय स्वाहा। रुद्राय स्वाहा। ॐ रुद्राय स्वाहा। अतो जन्नारो अगो जेतेन सर्वदा अरुतो। ॐ भगवान शिव रुद्र। गए हवन के लिए। तब उठिए, भी करते रहिए ना। क्या है, आहुति छूट जाती है ना, जब एकता का चाहिए जितना मिल नहीं पाता तो आहुति कर दीजिए। जब आदमी स्वाहा। ओम शक्तिधराय स्वाहा। ओम महेश्वराय स्वाहा। ओम शूलपाणये स्वाहा। ओम महादेवाय स्वाहा। ओम परिधये स्वाहा। ओम चतुःपुरेभ्यो स्वाहा। ओम ऋग्वेदाय। ओम अश्वत्तराय स्वाहा। ओम शूलिने। ओम असिताङ्गभैरवाय स्वाहा। ॐ रुरुभैरवाय स्वाहा। ॐ चण्डभैरवाय स्वाहा। ॐ क्रोधभैरवाय स्वाहा। ॐ उन्मत्तभैरवाय स्वाहा। ॐ कपालीभैरवाय स्वाहा। ॐ भीषणभैरवाय स्वाहा। ॐ संहारभैरवाय स्वाहा। सबसे बड़े हैं और सबसे लेट में आया, देख लीजिए। शुचिः। शाला पे आए। शीघ्रता करें। जो लोग रह गए हैं हवन हेतु, वे हवन करने के लिए यज्ञशाला पे उपस्थित हों। यहीं से आ जाइए, बच्चा को बढ़ा लीजिए। ॐ यथाणप्रहाणं कवचं वारिकं भवेत् तद्वत्तैव घातानां शान्तिर्भूतवारिका शान्तिरस्तु पुष्टिः स्वाहा। गुरु मंत्र मिला हो तो गुरु मंत्र को पांच आहुति छोड़ लीजिए, यदि मिला हो तो। स्वाहा। ॐ सुधालापाय स्वाहा। ॐ पवनाय स्वाहा। ॐ पावनाय स्वाहा। ॐ स्वक्षेत्रपाददेवताभ्य स्वाहा। ॐ ॐ सिंहाय स्वाहा। ॐ मृगाय स्वाहा। ॐ यक्षाय स्वाहा। ॐ मेघवाहनाय स्वाहा। ॐ तीक्ष्णोष्ठाः। ॐ धनदाय स्वाहा। ॐ नागकर्णाय स्ववे स्वाहा। ॐ भक्तेश्वराय दिग्नाय स्वाहा। ॐ बन्धनाय स्वाहा। ॐ जपिकाय स्वाहा। ॐ मङ्गलाय स्वाहा। ॐ भीषणाय स्वाहा। ॐ कवयाय स्वाहा। ॐ घट्टाय स्वाहा। ॐ स्वाहा। आहुति छोड़ें। ॐ व्यापकाय स्वाहा। थोड़ा ये कुशा से अपने ऊपर जल छिड़क लीजिए, वो रखिए जल, जल कुशा। ॐ अपवित्र। हाँ, तो पंडित जी, अब तो आप बोल के निकलिए। ये पीछे का थोड़ा सीधा कर दो, सीधा कर दो। ऐसे बैठ जाए। साइड चेंज कर लीजिए आप लोग। चलो आज सब। जदा वृन्दाक्षायणायनं शतानीकाय। हमसे सब ले लेना। ॐ येन बुद्धो गिरिराजा दानवेन्द्रो महाबलाक्य स्थानं। बोलिए यज्ञ नारायण भगवान की जय। प्रारंभ है। हवन में आहुति प्रदान करें। ॐ मृगाक्षयै स्वाहा। ॐ मृगलोचनायै स्वाहा। ॐ जातवेदसे सर्वायै स्वाहा। ॐ कोटर्यै स्वाहा। ॐ स्फुर्नाशिकायै स्वाहा। ॐ विद्युत्प्रदायै स्वाहा। ॐ पराकाश्यायै स्वाहा। ॐ मार्जार्यै स्वाहा। ॐ चन्द्रविक्रमायै स्वाहा। ॐ शिशुघ्न्यै स्वाहा। ॐ पापहन्त्र्यै स्वाहा। ॐ काल्यै स्वाहा। ॐ रुद्रपायिन्यै। ॐ स्वतंत्रायै स्वाहा। ॐ वानरान्नायै स्वाहा। ॐ वृक्षाक्ष्यै स्वाहा। ॐ केकराक्ष्यै स्वाहा। ॐ बृहत्तुण्डायै स्वाहा। ॐ सुराप्रियायै स्वाहा। ॐ कपालहस्तायै स्वाहा। ॐ महाकाल्यै स्वाहा। स्वाहा। ओम अश्वग्रीवायै स्वाहा। ओम हयग्रीवायै स्वाहा। ओम वाराह्यै स्वाहा। ओम सर्वाणायै स्वाहा। ओम लोकितायै स्वाहा। ओम शिवाक्षायै स्वाहा। ओम मयूर्यै स्वाहा। ओम विकटान्नायै स्वाहा। ओम इनके साथ खाली साकल। इनको दे दीजिए। यदि गुरु मंत्र मिला हो तो गुरु मंत्र की। मिला गुरु मंत्र? हाँ, तो मन में गुरु मंत्र पांच पांच आहुति छोड़ लीजिए। इष्ट देवता को देवता तैयार किया। कुबेराय स्वाहा। ओम ईशानाय स्वाहा। ओम ब्रह्मणे स्वाहा। ओम अनंताय स्वाहा। ओम वास्तवपते प्रतिजानी हत्वां सर्वेषो नमेवो भवानः दुर्वेण स्वाहा। ओम आपवत्साय स्वाहा। ओम ब्राह्मणे स्वाहा। ओम शरक्यै स्वाहा। ओम विरायै स्वाहा। ओम पोतनायै स्वाहा। ओम नागराक्षस्यै स्वाहा। ओम स्कन्दाय स्वाहा। ओम अर्यमणे स्वाहा। ओम जृम्भकाय स्वाहा। ओम तिलवृक्षाय स्वाहा। ओम इंद्राय स्वाहा। ओम स्वाहा। ओम अग्नयो स्वाहा। ओम सावित्राय स्वाहा। ओम जयाय स्वाहा। ओम रुद्राय स्वाहा। ओम अर्यमणे स्वाहा। ओम सवित्रे स्वाहा। ओम विवस्वते स्वाहा। ओम विबुधाधिपाय स्वाहा। ओम पुष्पदत्ताय स्वाहा। ओम वरुणाय स्वाहा। ओम असुराय स्वाहा। ओम शोषाय स्वाहा। ओम पापाय स्वाहा। ओम रोगाय स्वाहा। ओम अहये स्वाहा। ओम मुख्याय स्वाहा। ओम भल्लाकाय स्वाहा। ओम पर्जन्याय स्वाहा। ओम जयंताय स्वाहा। ओम पुरुषाय स्वाहा। ओम सूर्याय स्वाहा। ओम सत्याय स्वाहा। अब वास्तव इसमें हवन सामग्री और डाल दीजिए। वास्तु का होगा पूरा हवन और ले लीजिए। हाँ, आज तुमको भी तिलक लगा दी। क्या पहले? स्वयं का नाम गोत्र, श्रीमद् भागवत सप्ताह ज्ञान यज्ञ होम कर्मणे श्रोता संख्या धर्म संपूर्ण प्राप्त वशिष्ठ गोत्र परमात्माचार्य संप्रदे। बस इसका कुंड और स्वाहा। स्वाहा। सर्वेभ्यो मातृकेभ्यः स्वाहा। स्वाहा। सर्वेभ्यो तीर्थेभ्यः स्वाहा। स्वाहा। श्री राधा कृष्णाभ्यां स्वाहा। स्वाहा। श्री सीतारामाभ्यां स्वाहा। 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 लक्ष्मीनारायणाभ्यां स्वाहा। ॐ उमामहेश्वराभ्यां स्वाहा। वाणीहिरण्यगर्भाभ्यां स्वाहा। कपिबन्धराभ्यां स्वाहा। सद्गुरुचक्रमूलेभ्यः स्वाहा। ॐ इष्टदेवताभ्यः स्वाहा। कुलदेवताभ्यः स्वाहा। ग्रामदेवताभ्यः।